आत्मीयेभ्यः सर्वेभ्यः नमो नमः। अद्य नीतिशतकस्य 15 पद्यं वयं पश्यामः। एतावत्पर्यन्तं मूर्खाणां निन्दनं कृतवान् कविः भर्तृहरिः इतः आरभ्य विदुषां विद्वत्तायाः च प्रशंसां करोति। पश्यामः कथं कृतवान् इति। शास्त्रोपस्कृतशब्दसुन्दरगिरशिष्यप्रदेयागमाः विख्याताः कवयो वसन्ति विषये यस्य प्रभोर्निर्धनाः तज्जाड्यं वसुधाधिपस्य सुधियस्त्वर्थं विनापीश्वराः कुत्स्यास्युः कुपरीक्षका न मणयो यैरर्घतः पातिताः। आदौ पदच्छेदं पश्यामः। शास्त्रोपस्कृतशब्दसुन्दरगिरः शिष्यप्रदेयागमाः विख्याताः कवयः वसन्ति विषये यस्य प्रभोः निर्धनाः तत् जाड्यं वसुधाधिपस्य सुधियः तु अर्थं विना अपि ईश्वराः कुत्स्याः स्युः कुपरीक्षकाः न मणयः यैः अर्घतः पातिताः। अत्र शास्त्रोपस्कृतशब्दसुन्दरगिरः, शास्त्रैः उपस्कृताः शास्त्रोपस्कृताः, शास्त्रोपस्कृताः शब्दाः शास्त्रोपस्कृतशब्दाः, तैः शास्त्रोपस्कृतशब्दैः सुन्दर्यः गिरः येषां तादृशाः इत्यर्थः। अत्र शास्त्रं नाम किं? व्याकरणन्यायकाव्यादिशास्त्राणि। शास्त्रपूतां वदेत् वाणीम् इति किञ्चित् सुभाषितं वदति। नाम व्याकरणादिशास्त्रैः परिष्कृतां वाणीम् अथवा परिष्कृतान् शब्दान् वयं प्रयुञ्ज्महे। नो चेत् तादृशी वाणी सुन्दरी न भवति अथवा सुष्ठु न भवति, शास्त्रशुद्धा न भवति। अतः अस्माकं शब्दाः, अस्माकं मुखात् ये शब्दाः निर्गच्छन्ति ते शास्त्रोपस्कृताः, उपस्कृताः नाम संस्कृताः भवेयुः इति अस्ति। अतः शास्त्रोपस्कृतशब्दाः, यदि तादृशशब्दानां प्रयोगं वयं कुर्मः तर्हि अस्माकं वाणी सुन्दरी भवति। गीः इति पदम् अस्ति अत्र। गृ इति धातुना निष्पन्नं पदं क्विप् इति प्रत्ययः अत्र अस्ति। अत्र विदुषाम् अथवा विद्वज्जनानाम् अत्र विशेषणम् अस्ति। येषां वाणी गिरः शास्त्रोपस्कृतशब्दैः सुन्दर्यः जाताः सन्ति, तादृशाः विद्वांसः इत्यर्थः। तत्र शब्दः नाम शास्त्रे शब्दस्तु वाचकः, यद्यद्वदति तत्सर्वं। गीः नाम गीर्वाग्वाणी सरस्वती वाणी इत्यर्थः। अतः तादृशवचोयुक्ताः विद्वांसः सन्ति इत्यर्थः। अत्र विदुषां विशेषणम्। अन्यत् विशेषणं ददाति शिष्यप्रदेयागमाः। शिष्यः नाम छात्रः, छात्रान्ते वासिनौ शिष्ये इति अस्ति। शिष्येभ्यः प्रदेयाः शिष्यप्रदेयाः, तादृशाः आगमाः नाम शास्त्राणि वाङ्मयम् इत्यर्थः। प्रदेयाः इत्यत्र दा धातुः अस्ति, प्र इति उपसर्गः, ण्यत् इति प्रत्ययः अस्ति।
नाम तेषां समीपे तादृशाः आगमाः सन्ति ये शिष्येभ्यः दातुं योग्याः सन्ति। नाम अत्युन्नतं ज्ञानम् अस्ति इत्यर्थः, अत्युन्नतज्ञानयुक्ताः। कारणद्वयेन, नाम सुन्दरीभिः वाणीभिः युक्ताः, तथैव शिष्येभ्यः प्रदातुं योग्यैः आगमैः युक्ताः पंडिताः विख्याताः जाताः। विख्याताः कवयः। विख्याताः इत्यत्र ख्या इति धातुः, वि इति उपसर्गः, क्त प्रत्ययः अस्ति। प्रतीते प्रथितख्यात वित्त विज्ञान विश्रुताः, प्रथिताः ख्याताः विश्रुताः इत्यादीनि पदानि सन्ति विख्याताः इत्यस्य। तादृशाः कवयः, कवयः नाम धीरो मनीषी ज्ञः प्राज्ञः संख्यावान् पंडितः कविः। कविः नाम अत्र पंडितः इत्यर्थः। यः काव्यं करोति सः अपि कविः। कवेः कर्म काव्यम् इत्युक्तिः अस्ति एव। कवते सर्वं जानाति वर्णयति इति वा कविः। तादृशाः कवयः वसन्ति। वसन्ति नाम जीवन्ति, वासं कुर्वन्ति। कुत्र वासं कुर्वन्ति? विषये। अत्र विषये इत्युक्ते राज्ये इत्यर्थः स्वीकरणीयः। विषये राज्ये कुत्र? कस्य राज्ये? यस्य प्रभोः, यस्य प्रभोः राज्ये। प्रभोः नाम, प्रभुः नाम अधिभूर्नायको नेता प्रभुः परिव्रढोऽधिपः। अधिपः राजा इत्यर्थः। यस्य प्रभोः राज्ये विख्याताः कवयः वसन्ति। कथं वसन्ति? निर्धनाः वसन्ति। निर्धनाः नाम धनहीनाः। निर्गतं धनं येभ्यः ते धनहीनाः वसन्ति। यस्य प्रभोः राज्ये कवयः, विख्याताः कवयः धनहीनाः वसन्ति। तत्र दोषः कस्य इति प्रश्नः उदेति। तत्र कविः समाधानं वदति, नाम दोषः कस्य इति स्पष्टतया वदति। तज्जाड्यं वसुधाधिपस्य। तत् वसुधाधिपस्य जाड्यं। जडस्य भावः जाड्यं, श्यन्यति प्रत्ययः अस्ति। मौर्ख्यम् इत्यर्थः, मूर्खता। प्रभोः नाम वसुधाधिपस्य मूर्खता। तत् इत्यत्र अत्र सा इति स्वीकरणीयं, मूर्खता इति स्वीकुर्मः चेत् तत् जाड्यं। वसुधाधिपस्य जाड्यं। वसुधायाः अधिपः वसुधाधिपः। वसुधा नाम वसूनि रत्नानि दधाति धारयति इति वा वसुधा। भूमिः इत्यर्थः। रत्नगर्भा वसुन्धरा इति उक्तिः प्रसिद्धा एव अस्ति। सर्वसः वसुमती वसुधोर्वी वसुन्धरा इत्यपि कोशे उक्तमेव अस्ति। वसुधायाः अधिपः वसुधाधिपः, तस्य जाड्यं यत् उपर्युक्तम्। सुधियस्त्वर्थं विनापीश्वराः। सुधियः संसुधिः कोविदो बुधः सुष्ठु ध्यायन्ति इति सुधियः। सुधियः नाम विद्वांसः इत्येव अर्थः। विदुषां स्थितिः कथं भवति? ते अर्थं विना अपि ईश्वराः। अर्थं नाम अत्र धनं। धनं विना अपि ते ईश्वराः एव भवन्ति। प्रभवः तु अधिकारयुक्ताः इति कारणतः ईश्वराः, परन्तु अत्र कथम्? ईश्वराः नाम किम्? इभ्य आढ्यो धनी स्वामी त्वीश्वरः पतिरीशिता इति कोशे उक्तमस्ति। एते तु विद्वांसः
आत्मसंयमयुक्ताः अपि भवन्ति, पुनः विद्याधनं तेषां समीपे अस्ति इति कारणतः ते अपि ईश्वराः एव सन्ति। अतः अर्थं विना अपि ते विद्याधनयुक्ताः ईश्वराः। अतः अत्र दोषः तेषां भवितुं नार्हति यदि ते निर्धनाः सन्ति। तर्हि तत् निश्चयेन वसुधाधिपस्य एव जाड्यम् अस्ति। तदर्थं कविः एकं दृष्टान्तं ददाति अत्र समर्थनार्थम्। अन्तिमपादे कुत्स्यास्युः कुपरीक्षकाः न मणयः यैरर्घतः पातिताः। कुत्स्याः स्युः, कुत्सा निन्दा च गर्हणि, निन्द्याः, कुत्स्याः नाम निन्द्याः। के निन्द्याः? कुपरीक्षकाः। परीक्षां यः करोति सः परीक्षकः। कस्य परीक्षा? रत्नस्य परीक्षा। तत्र यदि सः रत्नानां लक्षणानि सम्यक् जानाति तर्हि सः सुपरीक्षकः भवति। यदि सः सम्यक् न जानाति तर्हि सः कुपरीक्षकः भवति, कुत्सितः परीक्षकः भवति। अर्थात् तादृशाः परीक्षकाः यदि रत्नानां परीक्षां कुर्वन्ति ते कथं तस्य मूल्यस्य निर्धारणं कर्तुं शक्नुवन्ति? ते कुत्स्याः, निन्द्याः भवन्ति। ते तस्य मूल्यं ज्ञातुं न शक्नुवन्ति, अतः मूल्यं न्यूनम् अस्ति इति निर्णयं श्रावयन्ति। अतः तादृशसन्दर्भे के गर्हणीयाः? निन्द्याः रत्नानि न, कुपरीक्षकाः निन्द्याः। रत्नानां मूल्यं तु तथा भवति एव। मूल्यनिर्धारणं किञ्चित् नीचैः अभवत् चेदपि तस्य मूल्यं तु तथैव तिष्ठति एव। दोषः तु परीक्षकाणाम् अस्ति। यैः अर्घतः पातिताः। अर्घः नाम अर्घः मूल्ये पूजा विधावर्घो इति उक्तमस्ति। नाम अर्घः नाम मूल्यम् इत्यर्थः। अत्र तस्य मूल्यं न्यूनं न भवति। अर्घतः पातिताः। अर्घतः नाम मूल्यम् अधः पातितमस्ति। कैः? कुपरीक्षकैः। अर्घतः मणयः पातिताः, तत्र अधः पातिताः। एते मूल्यहीनाः इति निर्णयं कृत्वा ये पातिताः मणयः, तर्हि दोषः कस्य? कुपरीक्षकस्य अस्ति, न तु रत्नानाम् इति स्पष्टतया कविः वदति। तत्र सदाश्रयेण शोभन्ते पंडिता वनिता लताः। पंडितानाम् आश्रयदानं राज्ञां कर्तव्यं भवति। यदि ते कर्तव्यं न कुर्वन्ति तर्हि पंडिताः निर्धनाः तिष्ठन्ति। आश्रयेण विना, सम्माननेन विना, तेषां सम्माननं कृत्वा तेषां जीवनार्थं यद्यद् आवश्यकं तस्य पूर्णं राज्ञां कर्तव्यं भवति। अतः अत्र राज्ञां निन्दा मुख्या नास्ति। तर्हि राजाश्रयः न प्राप्तः चेदपि विदुषां विद्वत्ता अधः न गच्छति इत्यपि अत्र अर्थः अस्ति। अत्र शार्दूलविक्रीडितं वृत्तम् अस्ति। अत्र निर्धनाः अपि अर्थं विनापि ईश्वराः। निर्धनाः कवयः ईश्वराः।
इति यदुक्तमस्ति तत्र विरोधाभासालङ्कारः अस्ति। अन्तिमपादे दृष्टान्तः अत्र दर्शितः इति कारणतः दृष्टान्तालङ्कारः अपि अत्र वर्तते। पुनः एकवारम् अन्वयं पश्यामः। शास्त्रोपस्कृतशब्दसुन्दरगिरः शिष्यप्रदेयागमाः विख्याताः कवयः यस्य प्रभोः विषये निर्धनाः वसन्ति तत् वसुधाधिपस्य जाड्यम् सुधियः तु अर्थं विना अपि ईश्वराः यैः मणयः अर्घतः पातिताः ते कुपरीक्षकाः कुत्स्याः स्युः न मणयः। अत्र मणयः इति द्विवारं स्वीकरणीयं भवति अन्वयकरणसमये। अस्तु, एतत् पद्यं डॉक्टर विद्वान् कुरु गणपतिभट्टमहोदयेन मधुरया वाण्या गीतमस्ति, तत् वयं शृणुमः। धन्यवादाः सर्वेभ्यः। शास्त्रोपस्कृतशब्दसुन्दरगिरः शिष्यप्रदेयागमाः विख्याताः कवयो वसन्ति विषये यस्य प्रभोर्निर्धनाः तज्जाड्यं वसुधाधिपस्य कवयो ह्यर्थं विनापीश्वराः कुत्स्याः स्युः कुपरीक्षका न मणयो यैरर्घतः पातिताः।